गणेशपुराणं क्रीडाखण्ड चत्वारिंशोऽध्यायः। पार्वत्या तेजात्सुतोत्पत्तिः। गृत्समद उवाच ततः केदारमगमन् सर्वे देवर्षयस्तदा व्यजिज्ञपो पद्मभवं स शिवं सर्ववित्तमं प्रणम्य शिरसा सर्वे वागीन्द्राग्निपुरःसराः देवर्षय ऊचुः पदभ्रष्टा वयं देवाः स्वाचारन्मुनयोऽपि च दुरासदभिया देव स्नानं कर्तुं न चक्षमाः केनास्मै वरो दत्तो येनासो भुवनेश्वरः जातो दुष्टो वधश्चास्य कस्मात् एतद्विचिन्त्यत येनैव सौख्यं लोकानां तत्कर्तव्यं दयालुभिः क उवाच इति तद्वचनं श्रुत्वा प्रोवाच चतुराननः उपायं कथयिष्यामि तद्वधाय सुरर्षयः यदा तेन तपस्तप्तं दारुणं बहुवासरं ददावस्मै वरान् देवो ह्यनन्तानम्बिकापतिः येनं यो घातयेद्देवः स नास्ति भुवनत्रये कदाचित् देवदेवोऽसौ गुणत्रय विभागकृत् अहं शिवश्च विष्णुश्च त्रिधा जाता यदाज्ञया गुणत्रय विभागात् स गुणेश इति पप्रथे विश्वव्यापी च मायावी विश्वकर्तापहारकः गुणातीतो गणेशश्च परात्परतरः शिवः बिभ्रूयात् सोऽवतारं चेत् पार्वत्या जठरे विभुः तदैव तस्य नाशः स्यान्नान्यथा सुरसत्तमः स्तुवन्तु सर्वे तस्मात् तं विश्वचिन्ताकरं प्रभुम् आदौ कुरुत तां देवीं प्रसन्नां भववल्लभां तत्तेज सम्भवो बालो दुरासदवधे भवेत् एवमेव वरस्तेन शङ्करेण कृतोऽस्यः मुनिरुवाच एवं वाक्यं ब्रह्ममुखाच्छ्रुत्वा देवा जहर्षिरे तुष्टुभुर्भव कान्तां तां भवानीं भक्तवत्सलां देवर्षय ऊचुः नथास्महे त्वां जगदेकहेतुं परात्परां विश्वविचित्रशक्तिम् अचिन्त्यरूपां त्रिदशैरशेषैर्शेषवन्द्यां त्रिगुणां गुणेशां धराधरां त्वां धरणीस्वरूपाम् आधारभूतां स्थिरजङ्गमानां त्रैलोक्यसारां त्रिगुणादिभूतां त्रयीतनुं तां त्रिदशस्वरूपां नथास्महे देवी वरप्रदां त्वाम् विष्णोर्विमोहां पददां सुराणां भक्तार्तिहन्त्रीं सकलार्थदात्रीं
त्रैलोक्यकर्त्रीं निखिलार्थगोप्त्रीम् एवं स्तुता तदा देवी जगादसुरसत्तमान् वृणुध्वं वाञ्छितं देवाः स्तोत्रेणानेन तोषिता ददामि सकलान् कामान् भवतां ये मनोगतान् तत ऊचो सुरा सर्वे वृत्तान्तं ब्रह्मणेरितम् तत ऊचे च तान् देवी स्तुवन्तो गणनायकम् शुभाशुभस्य यः कर्ता सर्वसिद्धिकरो विभुः अवाप्त सर्वकामार्थः सर्वस्य जगतः पिता ततस्ते तुष्टुवुर्देवं भक्त्या सर्वे विनायकम् देवर्षये ऊचुः नतास्मो विघ्नकर्तारं दयालुं सर्वपालकं सर्वस्य जगतो येतुं सर्वव्यापिनमीश्वरम् अनेकशक्तिसंयुक्तं सर्वकामप्रपूरकम् दीनानुकम्पिनं देवं सर्वज्ञं करुणानिधिम् स्वेच्छोपात्ताकृतिं नानाह्यवताररतं सदा गुणातीतं गुणक्षोभं चराचर गुरुं विभुम् एकदन्तं द्विदन्तं च त्रिनेत्रं दशहस्तकं शुण्डदण्डमुखं विघ्नाशनं पापहारकम् भक्तानां वरदं नित्यं सृष्टिस्थित्यन्तकारकम् अनादिमध्यनिधनं भूतादिभूतवर्धनम् त्रिलोकेशं सुराधीशं दुष्टदानवमर्दनम् लम्बकर्णं बृहद्भानुं व्यालभूषाधरं शुभम् एवं स्तुत्वा तु तं देवं गणेशं सर्वसिद्धिदं शुश्रूवस्ते नभो वाणीं मा भूद्वो मानसो ज्वरः दुरासदं महावीर्यं हनिष्यामि भयङ्करम् इति श्रुत्वा नभो वाणीं पुनः शङ्करमाययोः ध्याननिष्ठं च ते दृष्ट्वा प्रणम्योच्चुश्च पार्वतीं देवावुचुः न जानीमो नभो वाणीं केनेमामीरितां शुभे हरस्य ध्याननिष्ठात्वात् कथं कुर्मो किलेश्वरी देव्युवाच दैत्यो देवा इदानीं यो निश्चरं समरिष्यति तस्य क्रोधेन तप्ताया निश्वसन्त्या पुनः पुनः आस्यान्नासा पुटान्नेत्रा निःसृतं तेज उत्तमं ज्वालामालाकुलं दग्धुं ब्रह्माण्डमिव चोद्यतम् प्रत्याहत धृषः सर्वे ददृशुर्ज्ञानचक्षुषा वैनायकी महामूर्तिं दशहस्तां तमोनुदाम् बिभ्रतीं मुक्कुटं रत्नकोटिसूर्यसमप्रभाम् विद्युत्प्रभा महारत्नकुण्डलेरधनं शुभम् दिव्याम्बरे च सिन्दूरमयुधानि दशैव च कस्तूरीतिलकं भाले मालां हृदि फलान्विताम् यत्तेजो व्यानशे विश्वं
प्रलयानलसन्निभम् व्यालयज्ञोपवीतं च ज्ञात्वा नेमुसुरास्तदा प्रार्थयामासुरतते आनन्दघनमीश्वरम् दृष्टोति योगगम्यस्त्वम् अप्रतर्क्यो व्ययस्वराट् निरामयो निराभासो निर्विकल्पो जरोमरः सर्वस्वरूप सर्वेशः स्वप्रकाशो जगन्मयः अव्यक्तो जगदाधारो ब्रह्मरूपो किलार्थदृक् पुराणपुरुषो ज्ञानमूर्तिर्वाचामगोचरः वयं धन्या दृष्ट्वा तं ननृतुः मुनिर्वाच यथा देवैर्वणितोऽसौ तेजोरूपी विनायकः एवमेव जगन्माता प्रशंस गजाननं निर्गुणं यन्निराकारम् अव्यक्तं सर्वगम्परम् ध्यानगम्यं चिदाभासं सच्चिदानन्दविग्रहम् सर्वव्यापी जगद्धेतुरद्य यावद्विचिन्तितम् विनायकस्वरूपेण साकारं दृष्टमध्ययत् अवतीर्णं मम गृहे हन्तु दैत्याननेकशः जगतामुपकाराय पातुं विश्वं चराचरम् पुपूज पार्वती भक्त्या ददौ सिंहं स्ववाहनम् वक्रतुण्डेति नामास्य दद्रे सर्वार्थदंड्रुणाम् दुरासदस्य च वधं प्रार्थयामास तं तदा देवानां च पदप्राप्तिं निस्सपत्नामयाचयत् देवानां च पदप्राप्तिं निस्सपत्नामयाचयत् इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते ४४ अध्यायः।